हरिः ओम पवित्र वैष्णव्योगविर्वावृतौ पवित्रेण सूर्यस्य रश्मिभिः तस्यते पवित्रपते पवित्रपूतस्य यत्कामः पुनीतस्य आचम्यों केशवाय नमः स्वाहा। ॐ नारायणाय नमः स्वाहा। ॐ माधवाय नमः स्वाहा। ॐ गोविंदेति अस्तु प्रख्यात्य प्रणवस्य परब्रह्म परमात्मा देवता देवी गायत्री छन्द शशिशुद्धस्य सर्वेषां प्राणायामे विनियोगं भूवं भुवं स्वं महं जनं तपं सत्यम्। ॐ आपो ज्योतिरसंवृतं ब्रह्मभूर्भुवस्वरों मा शिखाबन्धनं ममानसोपेतने मानायुतिमानो गोपमानो अश्वैकोदेरिकमानो धीरानुद्रमामिनौ बधिरे हविक्मन्तः सदमित्वा हवामहे। ॐ अग्नये नमः। अनन्तानन्तादिकोटि नमस्कारान् समर्पयामि, प्रार्थयामि, नमस्करोमि। आहुति उसमें एक आहुति डालते हैं तब खाना। ओम प्रजापतये इदं प्रजापतये इदं नमः। ओम इंद्राय स्वाहा इदं इंद्राय इदं नमः। ओम अग्नये स्वाहा इदं अग्नये इदं नमः। ओम सोमाय स्वाहा इदं सोमाय इदं नमः। अस्ति जनमादाय एवं विशेषेण विशिष्टायां पुण्यस्थितो नाम गोत्रोच्चारः ऋणमुक्त्यार्थे ऋणमुक्तीश्वर ओमाख्येन कर्मणा अन्तर्गतेन ग्रह होमहं यच्छे। ॐ गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वतो मम अमजानि गर्भधमातमजाति गर्भधं। ॐ गणपतये स्वाहा। ॐ अम्बे अम्बिकम्बालिके नमानयति कृष्णो स सत्यश्वकः सुभद्रिकां कान्तिलवासिनीं। ॐ अम्बिकायै स्वाहा। ॐ आकृष्णेन तदावर्तमानो हिरण्येन सवितारथेन देवो जातिभुवनानि पश्यन्। सूर्याय स्वाहा। ॐ सूर्याय स्वाहा। ॐ सूर्याय स्वाहा। ॐ सूर्याय स्वाहा। ॐ इमं देवा असपत्नकं महते क्षत्राय महते ज्येष्ठाय महते जानराज्याय इन्द्रसेन्द्रियाय पुत्रममुखे पुत्रमस्येभिष एकवो मी राजा सोमोऽस्माकं ब्राह्मणानाग्मुराजा स्वाहा। ॐ सोमाय स्वाहा। ॐ सोमाय स्वाहा। स्वाहा। ॐ सोमाय स्वाहा। अपागुरेतागुषिजिन्वती स्वाहा। भूमाय स्वाहा। स्वाहा। भूमाय स्वाहा। स्वाहा। भूमाय स्वाहा। स्वाहा। भूमाय स्वाहा। स्वाहा। ॐ उद्बुध्यस्वाग्ने प्रतिराष्टापूर्ते सगोषजेतामयञ्च अस्मिन् सदते अद्यस्मिन् देवा जजमान च श्रीगतौ। ॐ बुधाय स्वाहा। ॐ बुधाय स्वाहा। स्वाहा। बुधाय स्वाहा। स्वाहा। ॐ बृहस्पति जतेदयच्छवसरित प्रजा ततस्मा सुद्रविणं देहि चित्रं मा। ॐ बृहस्पतये स्वाहा। बृहस्पतये स्वाहा। बृहस्पतये स्वाहा। स्वाहा। ॐ सोमन्नात् परिसुतो रसं ब्रह्मणाभ्यपिबत्सरं वयः सोमं प्रजापतिः ऋतेन श्रियमिन्द्रियं विपाणगुं सुग्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा। ॐ शुक्राय स्वाहा। ॐ शुक्राय स्वाहा स्वाहा। ॐ शन्नो देवीरविषयापो भवन्तु प्रीतये सञ्जौरविश्रवन्तु नः स्वाहा। ॐ शनैश्चराय ॐ शनैश्चराय ॐ शनैश्चराय स्वाहा शनैश्चराय स्वाहा। कयानचित्रा अवधूते सदा वृतः सकाकया सृष्टया वृता स्वाहा स्वाहा ॐ राहवे स्वाहा स्वाहा। ॐ राहवे स्वाहा स्वाहा। केतं गृणवन्न केतवे पेशो मृजा अपेशसे समुखद्विरजा यथा स्वाहा स्वाहा केतवे स्वाहा केतवे स्वाहा केतवे स्वाहा केतवे स्वाहा। ईश्वराय स्वाहा ईश्वराय स्वाहा ओमाय स्वाहा ओमाय स्वाहा स्कन्दाय स्वाहा स्कन्दाय स्वाहा विष्णवे स्वाहा विष्णवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा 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 यमाय स्वाहा यमाय स्वाहा कालाय स्वाहा कालाय स्वाहा चित्रगुप्ताय ॐ चित्रगुप्ताय ॐ अग्नये ॐ अग्नये ॐ अद्यः ॐ अद्यः स्वाहा ॐ पृथिव्ये स्वाहा पृथिव्ये स्वाहा विष्णवे स्वाहा विष्णवे स्वाहा इन्द्राय स्वाहा इन्द्राय स्वाहा ॐ प्रजापतये स्वाहा ॐ प्रजापतये स्वाहा ॐ सर्पाय स्वाहा सर्पाय स्वाहा ॐ ब्रह्मणे स्वाहा ॐ ब्रह्मणे स्वाहा ॐ गणपतये स्वाहा गणपतये स्वाहा दुर्गायै स्वाहा दुर्गायै स्वाहा वायव्ये स्वाहा वायव्ये स्वाहा ॐ आकाशाय स्वाहा ॐ आकाशाय स्वाहा ॐ अश्विभ्यां स्वाहा ॐ अश्विभ्यां स्वाहा ॐ वास्तुस्पतये स्वाहा ॐ वास्तुस्पतये स्वाहा ॐ क्षेत्राधिपतये स्वाहा क्षेत्राधिपतये स्वाहा ॐ इन्द्राय स्वाहा इन्द्राय स्वाहा अग्नये स्वाहा अग्नये स्वाहा ॐ यमाय स्वाहा यमाय स्वाहा ॐ निवृत्तये स्वाहा ॐ निवृत्तये स्वाहा वरुणाय स्वाहा वरुणाय स्वाहा ॐ वायव्ये ॐ वायव्ये ॐ सोमाय ॐ सोमाय ॐ ईशानाय ॐ ईशानाय ॐ ब्रह्मणे ॐ ब्रह्मणे ॐ अनन्ताय ॐ अनन्ताय ॐ राहुराहुदयोऽभ्यन्तो विप्रायमतिं देखावि विषुप्रियाणावोहमिकमूर्जकं समग्रभमुपयामग्रहीतोऽसीन्द्राय त्वां जुष्टं गृह्णामि खते जोनिरिन्द्राय त्वां जुष्टतमं मा स्वाहा। ॐ असंख्याता सहस्राणि रुद्रादिगुम्यां महदेका गुन्द्रात्रियोजने वदन्माने तन्मति स्वाहा। ॐ असंख्याता सहस्राणि रुद्रादिगुम्यां महदेका सहस्रयोजने वदन्माने तन्मति। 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 मम संख्याता सहस्राणि जे रुद्रादिगुम्यां सहस्रयोजनेव धन्वानि तन्मसि। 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 मम संख्याता सहस्राणि जे रुद्रा। ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुख्याय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरत्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ नीलकण्ठाय ॐ सद्योजाताय। ॐ वामदेवाय ॐ अघोरवृद्ध्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ त्रिकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरवृद्ध्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ कण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरवृद्ध्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ कण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरवृद्ध्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरवृद्ध्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरवृद्ध्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरवृद्ध्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय। मकर लगी रहो लगा मकर। ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय अनन्तवैराग्यसिद्धाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय अनन्तवैराग्यसिद्धाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय। ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हृदयाय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृद्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय। ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरवृत्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने नियुक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय ॐ अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय ॐ सर्वात्मने ॐ त्रिनेत्राय ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय ॐ सद्योजाताय ॐ वामदेवाय ॐ अघोरवृत्याय ॐ तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय ॐ शिवाय स्वाहा ॐ सर्वात्मने ॐ त्रिनेत्राय स्वाहा ॐ हराय ॐ इन्द्रमुखाय ॐ श्रीकण्ठाय सद्योजाताय ॐ वामदेवाय ॐ अघोरहृदयाय तत्पुरुषाय ॐ ईशानाय ॐ अनन्तधर्माय ॐ ज्ञानभूताय अनन्तवैराग्यसिंहाय ॐ प्रधानाय ॐ व्योमात्मने ॐ युक्तकेशात्मरूपाय अनेन होमेन श्रीऋणमुक्तेश्वर प्रियतां नमः साम्ब सदाशिव ऋणमुक्तेश्वर चरणारविन्दार्पणमस्तु। हस्ते जलमादाय एवं विशेषेण विशिष्टायां शुभपुण्यस्थितो नाम गोत्रोच्चारः यजमानस्य अभीष्टसिद्ध्यार्थे नारायण होमं करिष्ये। ॐ सद्वेरगापुरकः सहस्राक्षपादं नारायणाय स्वाहा। ॐ पुरुषे वेदकुं सर्वं ब्रह्मावतां नारायणाय नमः स्वाहा। ॐ भूतानि त्रिपादश्यामृतं दिवि नारायणाय नमः स्वाहा। ॐ पादस्नेहा भवतु नः ततं सुगन्धामशासनानसने अभि नारायणाय नमः स्वाहा। ॐ ततो विराडजायत विराजो हरिपूरुकः सजारोऽत्रिचतुश्च भूमिमतो मुदः नारायणाय स्वाहा। ॐ तस्माद् संवृतं मृगदाज्यं वावसुस्तात्रे वायव्यानारण्याग्राम्याश्च जी। ॐ नारायणाय नमः स्वाहा। तस्माद् नारायणाय नमः स्वाहा। तस्मादस्वाजायन्त जे केतो भयादतः गावो भजति जातावजावयः नारायणाय नमः स्वाहा। तं। पञ्चभ्यं वरेगि प्रोक्षं पुरुषं जातमग्रतः तेन देवाय यन्त्रसाध्यादिगेष्टये नारायणाय नमः स्वाहा। ॐ चतुर्गं ददलोपतिरात्मकल्पयन्नामुखं किमशासत् किं बाहु किमूरु पादा उच्यते। नारायणाय नमः स्वाहा। ॐ ब्राह्मणस्य मुखमासीत् बाहुराजन्यः ऊरु तदस्य यद्वैषः पद्याङ्गुशूद्रो अजायत। ॐ नारायणाय नमः स्वाहा। ॐ चन्द्रमा मनसो जातचक्षुः सूर्यो जायत। नारायणाय नमः स्वाहा। ॐ नारायणाय नमः स्वाहा। ॐ तत्पुरुषेण ॐ नारायणाय नमः स्वाहा। ॐ सप्तास्यासन्परिदयस्ते सप्तसमितः पिताः देवादिनन्तर्मानावसन्तुर्गम्बरुमाः। नारायणाय नमः स्वाहा। ॐ जनेन जनमैरन्तदेवातानि धर्माणि धर्माण्यागन्नातेह ब्रह्मैमानः चन्द्रेन्द्रबुद्धिराभ्याः सन्ति देवाः। ॐ नारायणाय नमः स्वाहा। ॐ इदं विष्णुर्विजन्द्रमेन्द्रेधानि स्वाहा। अनेन होमेन श्रीनारायण प्रियतां नमः। एव पुनर्जन्मादाय एवं द्रव्यविशेषेण विशिष्टायां पूर्वपुण्यसुतो नाम गोत्रोच्चारः। मानसविष्टसिद्ध्यार्थे लक्ष्मीहोमहं करिष्ये। ॐ ह्रीं हिरण्यवर्णावर्णीं त्वं श्रीमहालक्ष्मी तामाहो जातवेदो लक्ष्मीमनपगामिनीं श्रीमहालक्ष्मी पूर्वामृतमध्यामतिनाद प्रबोधियं श्रियं देवीमुपवेशिमां देवी जुषितां श्रीमहालक्ष्मी स्वाहा। तां सोऽस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेवोपवेश्य महालक्ष्मी स्वाहा। गङ्गां प्रभासां येषां ज्वलन्तीं श्रियं लोके देवजिष्टां उदानां तां पद्मिनीं महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तवृक्षोऽधिवासस्य स्वाहा। वेतुमां देवसगकीर्तिश्च महिनाथ प्रादुर्भूतोऽसु राष्ट्रेऽस्मिन् दृष्ट्यं नृत्यं ददातु मे ॐ महालक्ष्मी स्वाहा। पाचामरां ज्येष्ठां लक्ष्मीं नाशयाम्यहं भूतिं तं वृद्धिं च सर्वान् निर्मूलय महालक्ष्मी स्वाहा। गन्धद्वारां दुराधर्षां नित्यवृतां परिणयमीश्वरीं सर्वभूतानां तामेहोपभ्रे श्रियं महालक्ष्मी स्वाहा। मनसः काममागोतिं वाचा सत्यमसि मयि पशूनां रूपमन्यस्य मयि श्रीः श्वेतामेषः महालक्ष्मी स्वाहा। कर्तमेन प्रजाभूता मयि सम्भव कर्तमां श्रियं वासयने कुले मातरं पद्ममालिनीं महालक्ष्मी स्वाहा। ॐ आपः श्रियन्तु स्निग्धानि चित्लीकवसने गृहे नित्यदेवी मातरं श्रियं वासयमे कुले ॐ महालक्ष्मी स्वाहा। आद्रां पुष्कर्णीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह महालक्ष्मी स्वाहा। आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह महालक्ष्मी स्वाहा। तामाहो जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दाशोस्तां विन्देयं पुरुषाणं श्रीमहालक्ष्मी स्वाहा। यः शुचिप्रेतो भूत्वा जुहो आदाचमनां सुप्तं पञ्चदशं च श्रीकामं सततं जपेतो श्रीमहालक्ष्मी स्वाहा। ॐ श्रीचते लक्ष्मी च पत्न्यां बहुधात्रे पार्श्वेन च प्राणिरूपमश्विनो व्याप्तं सर्वलोकं श्रीमहालक्ष्मी स्वाहा। हस्ते जलमादाय एवं विशेषेण विशिष्टायां स्वपुण्यसुतो नाम गोत्रोच्चारः। मम गृहे भूत प्रेत पिशाच दोष परिहारार्थं त्र्यम्बक मन्त्रेण गुग्गलहोमहं करिष्ये। डाल दो पूरा। घी डाल दो। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मारुवारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात् स्वाहा। एवं गुणविशेषेण विशिष्टायां पुण्यस्थितो नाम गोत्र उच्चारः मम गृहे सर्वारिष्टपरिहारार्थं सर्वशत्रुपलक्षयार्थं सर्षपोमहं करिष्ये। सरसों ॐ सजोकाय इन्द्रगणो मरुद्भिः सोमं विवृद्राः सोरब्राह्मणजहिषद्रौरमृदु बाधा भयं कृणोहि भवतु नः स्वाहा। उदकस्पर्शः आत्मगजिल्लगा पुनर्जन्मादाय एवं गुणविशेषेण विशिष्टायां तु पुण्यस्थितो नाम गोत्रोच्चारा मम गृहे अलक्ष्मी विनाशार्थं दशविधलक्ष्मी प्राप्त्यार्थं सर्षहोम लक्ष्मी होम अहं करिष्ये। इसको साफ करो अच्छे से, झटक लो उसको, इसमें झटको ना, उल्टा में, हाँ झटको। इधर देखो, ॐ द्रेचते लक्ष्मी च पत्न्यां बहुरात्रे पार्श्वे नक्षत्राणि लोकमश्विनां जातं मायनं निघाणं सर्वलोकं मयिघाणं महालक्ष्मी स्वाहा। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वतरेभ्यो नमस्ते अस्तु स्वाहा। ॐ अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वतरेभ्यो नमस्ते अस्तु स्वाहा। नमस्ते अस्तु रुद्ररूपेभ्यः स्वाहा। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः स्वाहा। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः स्वाहा। अस्ति जन्मादाय एवं गुणविशेषेण विशिष्टायां पुण्यस्थितो नाम गोत्र उच्चारः ऋणमुक्तीश्वर होम सांगतासिद्ध्यर्थे न्यूनारिक्तदोषपरिहारार्थं यथाशक्ति प्रायश्चित होम अहं करिष्ये। ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ भूर्भुवः स्वः स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ भूर्भुवः स्वः स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ भूर्भुवः स्वः स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ भूर्भुवः स्वः स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ भूर्भुवः स्वः स्वाहा। सृष्टिकृत होम खाली लीजिए आशीर्वाद दो। ॐ अग्नये सृष्टिकृते स्वाहा। झटकी दो एनमग्नये सृष्टिकृते इदं नमः। यह पात्र थाली के झटके का सोई कमाल ठीक है आहुति। ॐ भूः स्वाहा इदं नमः। ॐ भुवः स्वाहा इदं वायवे नमः। ॐ स्वः स्वाहा इदं सूर्याय नमः। देवस्य श्रेष्ठो अवयासि शिष्टाः जजिष्ठोपनीतमः सोऽशुचानप्रिवाद्रेघाकुशितमु मतः स्वाहा। इदमग्निवरुणाभ्यां नमः। ॐ सत्पन्नो अग्ने वमो भवति ने दृष्टो अस्या उभसो अवैश्वनो वरुणोभिः सुहौ न एधि स्वाहा। इदमग्निवरुणाभ्यां नमः। ॐ मयाश्चाग्रे नभिषष्टिपाश्च सत्य आमित्वमया असे अयानो जघ्नं वा वास्यानो देहि वेकजगुं स्वाहा। इदमग्ने ऐसे च नमः। ॐ जेते शतं वरुणजे सहस्रं जगियाः पाशा वितता महान्तः तेभिरन्यो अद्ये सवितोत विष्णुर्विश्वे मुञ्चत अमृत स्वर्गाः स्वाहा। इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्य स्वर्गेभ्यश्च नमः। ॐ उदुत्तमं वरुणपाशमस्माद्वादमं विमोचमगुं तथाय अथा वयमादित्य व्रते तवा नागसो अदितये स्याम स्वाहा। इदं वरुणाय आदित्याय आदितये च नमः। ॐ प्रजापतये इदं प्रजापतये इदं नमः। दीपदानं कपूर रख दो, कपूर। चला ॐ राज्ये दिशे स्वाहा, राज्ये दिशे स्वाहा, दक्षिणाये दिशे स्वाहा, राज्ये दिशे स्वाहा, प्रतीचे दिशे स्वाहा, वाच्ये दिशे स्वाहा, दिशे दिशे स्वाहा, वाच्ये दिशे स्वाहा, वाये दिशे स्वाहा, वाच्ये दिशे स्वाहा, वाच्ये दिशे स्वाहा। हाथ जोड़ो। ओम इंद्रादि दशि दिक्पालान् साङ्गान् परिवारं सायुधान् च शक्तिकान् एभिर्गन्धाक्षतपुष्पे अहं पूजयामि। ॐ इन्द्रादि दश दिक्पालेभ्य साङ्गेभ्य सपरिवारेभ्य सायुधेभ्य सशक्तिकेभ्य एतां सदीपमश्वत्बलिं समर्पयामि। भो भो इन्द्रादि दश दिक्पालाः दिशं रक्षत बलिं रक्षत मम सकुटुम्बस्य सपरिवारस्य अभिधेय कुरुत। आयुकर्तारः क्षेमकर्तारः शान्तिकर्तारः पुष्टिकर्तारः दृष्टिकर्तारः निरुद्धकर्तारः कल्याणकर्तारः वरद सुखदो भवेत्। अनेन बलिदानेन इन्द्रादि दशदिक्पालः प्रियतान्न मम। केतोपाल हाथ जोड़ो। नहीं स्पर्शन नहीं चैत्रत्याय देवाः विश्वपालाय नमः। करोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। क्षेत्रपाल महाबाहो महाबलपराक्रमः क्षेत्राणां रक्षणार्थाय बलिं नय नमोऽस्तु ते। क्षेत्रपालाय साङ्गाय भूतप्रेत पिशाच डाकिनी शाकिनी पिशाचिनी मारिगण वेतालादि परिवार सहिताय सायुधाय शक्तिकाय सवाहनाय इमं चतुर्मुख दीप दधिभक्तबलिं समर्पयामि। भो क्षेत्रपाल सर्वोत्तम दिशं रक्षत बलिं रक्षत मम सकुटुम्बस्य सपरिवार सपदे कुरुत। आयुकर्ता क्षेमकर्ता शान्तिकर्ता तुष्टिकर्ता तुष्टिकर्तार निर्विघ्नकर्तार कल्याणकर्तार वरदो सुखदो भवत। अनेन बलिदानेन क्षेत्रपालः प्रियतान्न मम। पक्षी पूजन। ओम हिंकाराय स्वाहा, हिंगताय स्वाहा, गंधते स्वाहा, वरन्दाय स्वाहा, प्रोथते स्वाहा, प्रप्रोथाय स्वाहा, वंदाय स्वाहा, भ्राताय स्वाहा, निविष्टाय स्वाहा, उपविष्टाय स्वाहा, संगीताय स्वाहा, बलगते स्वाहा, सीनाय स्वाहा, शयानाय स्वाहा, स्वपते स्वाहा, जाग्रते स्वाहा, कूजते स्वाहा, प्रबुद्धाय स्वाहा, विजृम्भमाणाय स्वाहा, विस्तृताय स्वाहा, सगुंहानाय स्वाहा, उपस्थिताय स्वाहा, यनाय स्वाहा, प्रायणाय स्वाहा। जल क्षेत्र पवित्र तो वैष्णव नैतच्चकेयम् समर्पयामि। खड़े हो जाओ। तो नाव की कैसे पकड़ते हैं? छुआ लो, ऊपर से रखो, खड़े हो जाए, शाकल ले लो। ओम पूर्णादपि परापता सुपूर्णा पुनरापदा पुनरेणावह इखमूर्चगु स्वाहा। जी की धार लगाओ। असं रखील हा एकांतर तपेली। चलो फिर इसमें धार लगाओ तो नहीं गिरी, नहीं नहीं। हाँ पवितरामासे शतधारं वसु, पवितरामासे सहस्रधारं देवरवा सविता पुनः सुवसुः, पवितरेण शतधारि सुपवा कामधुक्षाः स्वाहा। भस्मोद्धार। प्रदक्षिणा कर लो एक। भस्मधारणं जायुगं जमदग्नेः दशपशदायुगं जतेवे अस्त्रायुगं एकासी आंगड़ी में लेने लगे थोड़ी सी सुपारी का। हर हर महादेव। अनेन होमेन ऋणमुक्तेश्वर महादेव, ऋणमुक्तेश्वर महादेव प्रियतां नमः। तस्य साम्ब सदा शिव ऋणमुक्तेश्वरार्पणमस्तु। नमः पार्वती पतये। हर हर।